ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं पञ्चाशत्तमं दशकं वत्सासुरवधवर्णनं बकासुरवधवर्णनम् तरलमधुकृद्वृन्दे वृन्दावने मनोहरे पशुभशिशुभिः साकौ वत्सानुपालनलोलुपः कलतरसको देव श्रीमन्विचेरितधारयन् कवलमुरलीवीद्रन् नेत्राभिरामधनुद्युतिः विहिदत जगधीरक्षल् लक्ष्मीकराम्बुजलालितं तटति शरणद्वन्द्वौ वृन्दावने त्वयि भावने किमिव न बभौ किमिव न बभौ सम्पूरितन्तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसुदलपे कान्ता रान्ते समीरन शीतले विपुल यमुना तीरे गोवर्धनाचलमूतसु ललित मुरलीनाद सञ्चारयन् खलु वासकं क्वचन दिवसे दैत्यो वत्साकृतिं त्वमुदैक्षताः रभस विलसत्पुच्छौ विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितं तमदचरणे विप्रामयन्मुकुरुच्छकैः उगचन महावृक्षे शिक्षेऽपि दक्षत जीवितं निपतति महादैत्ये जात्या दुरात्मनि दक्षणं निपतन जवक्षुण्णः क्षुण्णहु क्षोणीरुकक्षदकानने दिवि बृन्दारकाकुसुमोत्करैः शिरसि पवतो हर्षात् पश्यन्ति नाम तथा हरे सुरबिलतमामूर्धन् योद्वङ्कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सखेलमुदैरयः झटिति तनुजशेपे नोद्वगतस्तरुमण्डलात् कुसुमनिकरसोऽयं नूनं समेधि शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पादः पादुङ्कता पवतादयः ललितगरुदं प्रेक्षा मासुर्भगं खलु विस्मृतं शिरिधरकरुच्छेदे शैलमिवापरं विपदि सलिलं गोपौ राधे भवन्तमभित्रुतः सकिलनिखिलन्नग्नि प्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्याः कोट्या ददाशु भवान् विभो कलजविता कञ्चुञ्चञ्चु प्रकृह्य दधारतम् सपदि सगजां सन्दृष्टो वा सपदि सगजां सन्दृष्टो वा मृता खलु पूतनाम् अनुजमहमप्यक्रे गत्वा प्रतीक्षितुमेव वा शमननिलयै याते तस्मिन् बके सुमनो गणे किरति सुमनो वृद्धौ वृन्दावनागृहमय्यताः ललितमुरलीनाथन् दूरान् निशम्य वधूजनैः त्वरितमुपगम्य राधारूढमोदमुदीक्षितः जनित जननी नन्दा नन्दसमीरणमन्दिर प्रदिद वसते शौरे दूरीकृष्व ममामयन् इति श्रीमन्नारायणीये
वत्सासुरवधवर्णनं बकासुरवधवर्णनं चेति पञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकपञ्चशत्तमं दशकम् अघासुरवधवर्णनम्। तथाचन् व्रजशिशुभिः समं भवान् वनासने विहितमधिप्रेक प्रगेतरा समावृतो बहुधरवत्समण्डलैः सतेमनैर्निरगमदीशचेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चिदं त्रिभुवनपावनं व्रजः मगर्षयः पुलकधरैः कलेवरैः उदूहिरे धृतभवती क्षणोत्सवाः प्रचारयत्यविरलशात्तले तले पशून् विभो भवति शमं कुमारकैः अगासुरान्यरुणदगाय वर्तनी भयानकः सपतिशयानकाकृतिः मकाचलप्रतिमदनोर्गुगानिपः प्रसारितप्रतितमुखस्य कानने मुखोदरौ विहरणकौतुकात्कथाः कुमारका किमपि विदूरगे त्वयि प्रमादद प्रविशति पन्नगोदरं त्वदत्तनौ पशुपकुले शवासके विदन्निदं त्वमपि विभीषितप्रभो जुहुर्रुज्जनौ विशरणमाशु रक्षितुं गलोदरे विपुलितवक्ष्मणा त्वया महोरगे लुटति निरुद्धमारुते धृतं भवान् विदलितगण्डमण्डलो विमोचयन् पशुपशून् विनिर्यसौ शनन्ति विद्वतुभगमातमास्थितं मगासुरप्रभवमघो मघो मग विनिर्गते त्वयि तु निलीनमञ्जसा नपस्थले ननृदुरतो जगुःशुराः सविस्मयै कमलवादिभिशुरैरही अनुद्रुतस्तदनुगतकुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवानतनुदभोजनोत्सवं विशानिकामभिमुरलीनितम्बके निवेशयन् कमलधरकराम्बुजे प्रकाशयन् कलवचने कुमारकान् बुभोजितत्रिदशगणे मुतानुतः शुकासनं द्विगतव कोपमण्डले मकाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरै जगत्पदे मरुत्पुरी निलयगता करात् प्रपाहि माम् इति श्रीमन्नारायणीये अगासुरवधवर्णनं नाम एकपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रिपञ्चाशत्तमं दशकं ब्रह्महृदवत्सापकारवर्णनम्। प्रभाकरवर्णनं नाम अन्यावतारनिकरे निकरेष्वनिरीक्षितन्ते पुमादिरेगमभिवीक्ष्य तथागमोक्षे ब्रह्मा परीक्षितुमनास परोक्षभावं निन्येदवस्य गगनान् प्रपद्यत्यमायां वस्सानवीक्ष्य विवशे पशुभोत्करे ताना आनेतु कामैव दातृमता नुवत्ति त्वं स्वामि भुक्त कपलो गतवान् सतानि भुक्तान् सितो स्थिरोदित सरोज भव कुमारान् वत्सायुधस्तदनुकोपगणायुधस्त्वं शिख्यादिपाण्डमुरली धवलातिरूपक प्राग्वद्विहृत्य विभिनेषु चिराय सायं
त्वं माययाद बहुधा व्रजमाययात त्वामेव शिक्ष्य कवलादिमयं तथा नघ भूयस्त्वमेव पशुव सकबालरूपः कोरुबिनिप्पिरबि गोपवतुमयीभिः आसादितोऽसि जननि प्रतिप्रकर्षात् जीवं हि किञ्चिदभिमान वसास्वकीयं मत्वा धनुज इति रागपरौ वहन्त्यग आत्मानमेव दुपवन्तमवाप्य सूनं प्रीतिं युयुर्न कियति वनिताश्च गावक एवं प्रदीक्षण विजृम्भित हर्षभारनिःशेष गोपगणलालित भूरिमूर्तिं त्वामग्रजो विबुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषत हर्षावधौ नवपुरातन वत्सपाला दृष्ट्वा विवेकमश्रुणे दृढिने विमूढे प्रदिनवान् मकुडाङ्गदादि भूषांश्च चतुर्भुज युज सजलाम्बुतापान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयना नयनाभिरामा लीलानिमीलिततृषः सनकादियोगी यासे विधान् कमलभूर्भवतो ददर्श नारायणाकृतिं कृतिमशङ्क्य तत्थमानिरीक्ष्य सर्वत्र सेवकमभिः समवेक्ष्य दाता मायानिबहृतयो विमुमोहयावत् एको बभूवित तथा कबलात्तपाणि नश्यन्मदे तदनु विश्वपतिं मुकुस्त्वां नत्वा ननु तवति दातरिधामयाते बोधैः समं प्रमुदितैः प्रविशन्निकेतं वातालयादिपविभो परिपाहि रोगात् इति श्रीमन्नारायणीये ब्रह्मकृतवत्सावहारवर्णनं नाम पञ्चाशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अथ 350तमं दशकं धेनुकासुरवधवर्णनम् अतीत्यपाल्यं जगदाम्बते त्वम् उपेत्य वौकण्ठवयो मनयोज्ञम् उपेक्षवत्सावनमुत्सवेन प्रावर्तता गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेव दीनः तदेव देवा रपतास्तथा यत् कथाभिरामेण समो वनान्ते वनश्रियौ वीक्ष्य चरन् शुकेन शीतामम्नाम्न स्वसकस्य वाचा मोदादगाधेनुककाननं त्वम् उत्तालताली निवहेतुत्या बलेन दूदेत बलेन दोप्या मृदुः करश्चाप्य पतत्पुरस्तात् बलोत्करो धेनुकदानवोऽपि समुद्यतो दैनुकपालनेहं गतौ वदन्तैनुकमत्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन शुरोकयोद्धार मचीगनस्त्वम् तदीयभृत्यानभिजम्बुकत्वे नोभागदानक्रजसंयुतस्त्वं जम्बूफलानीव तथा निरास्तक कालेषु केलन् भगवन्निरास्तक विनिघ्नदि त्वय्यत जम्बुकौकं स नाम गत्वा वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धौ यदितेति मन्ये तवावतारस्य बलं मुरारे सञ्जातमत्येदि सुरैनुतस्त्वं सत्यं बलं जातमिहेतिहासे कालैः समन्तालबलान् यभुङ्क्ताः मधुत्रवशृन्धि बृकन्दितानि फलानि मेधो प्रवृन्धि भुक्त्वा
तप्तुश्च तप्तैर्भवनं बलो फलौघं वहत्पिरागा खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान् फलान् यदद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो वो त्वं मरुत्पुराधीश्वर पाहि रोगात् इति श्रीमन्नारायणीये तेनुगासुरवधवर्णनं नाम 350तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुःपञ्चाशत्तमं दशकं कालीयस्य यमुनाहृते निवासत्य कारणवर्णनम्। तस्यैवोत्कसौवरी नाम पूर्वं कालिन्द्यन्दद्वादशातं तपस्यन् मीनौ राधे स्नेहवान् भोगलोले साक्ष्यं साक्षादैष्यताग्रे कदाचित् त्वत्त्वाहं त्वं सशुदं तृषशूनं मीतं कञ्चित् जशदलक्षयन् सग तप्तश्चित्ते शक्तवानत्र चेत्त्वं जन्मोन्भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालीयक्ष्वेलदर्भा सर्भारादे कल्पितं भागमश्नन् तेन क्रोधा त्वत्पदाम्बोजबाजा पक्षक्षिप्तस्तत्तुरापं पयोगा घोरे तस्मिन् सूरजा नीरवासे तीरे वीक्षदाक्षेलवेग पक्षुव्रातापि पतन्तक कारुण्यात्वं त्वन्म नस्तेन जातं काले तस्मिन्नेकदा क्षीरपाणिं मुक्त्वा याते यामुनं काननान्तं तयुत्तामग्रीष्म भीष्मो मदत्ताः गोपाला व्यापिबन् क्षेलतोऽयं नश्यज्जीवान् विश्युताक्ष्मातलेतान् विश्वान् पश्यन्नच्युत त्वन्तयाद्रथ प्राप्योपान्तं जीवयामाचिदत्रा पीयूषाम्बो वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्विति युत्थिता गोपशङ्काः तिष्ट्वाग्रे त्वां त्वत्कृतं तत्विदन्तक त्वामालिङ्गन् दृष्टनानाप्रभावाः कावश्चैवल्मुक्तजीवाक्षणेन स्वीतानन्दा त्वां च तत्दृष्ट्वा पुरस्ता त्रागावौवृशर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो न शरीरे भूयस्यन्द काचिदानन्दमूर्छा आश्चर्योऽयं क्षेलवेगो मुकुन्दे युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवान् वित्वं मुक्तापाङ्गैरस्तरोगांस्तनोषि तातृभूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहातिनाथ इति श्रीमन्नारायणीये कालीयस्य यमुनाहृते निवासत्य कारणवर्णनं चतुःपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चपञ्चाशत्तमं दशकं कालीयनर्धनवर्णनम् अथ वारिनिघोरतरं पणिनं प्रदुवार्ययितुं कृतधीर्भगवन् धृतमारितधीरगणीपतरुं विषमारुतशोक्षितपर्णचयम् अधिरुह्य पदाम्बुरुहेण शतं नवपल्लवतुल्यमनोज्ञरुचा हतवारिणि दूरतरण्यपद परिपूर्णितघोरतरङ्गगणे भुवनत्रयवारपृथो भवदः गुरुभारविखम्बि विजृम्बि जला
परिमज्जयति स्म धनुःशतकं तडिनी झटिति स्फुटघोषवती अतति अतदिक्षु विदिक्षु परिक्षुभिद भ्रमितोदरवारिनिनादपरैः उदगादुतकादुरगाधिपतिः त्वदुपान्तमक्षान्तरुषान्तमनाः पनशृङ्गसहस्रविनिश्रुमर ज्वलदग्नि गणोग्रविशाम्बुधरं पुरतः पणिनं समयो समलोकयताः बहुशृङ्गिन मञ्जनशैलमिव जलदक्षिपरीक्षरतुक्रविशस्वसनोज्वं सनो विशस्वसजो वज वसनोष्म परश्च महाभुजगः हरिदस्य भवन्तमनन्दबलं समवेष्टय दस्फुटश्चेष्टमहो अविलोक्य भवन्तमथाकुलिते दटकामिनि बालगतेऽनुगणे व्रजगेहतलेप्यनिमित्तशतं समुदीक्ष्य गतायमुनां पशुपाः अखिलेषु विभो भवदीयदशां साम् अवलोक्य जिहासु शुचीवरं फणिबन्धनमाशु विमुच्य जवा उदगं यतशः सजुषा भवता अतिरुह्य ततः फणिराजपणान्ननुदे भवता मृदुपादरुचा कलशिञ्चितनूपुरमञ्जुमिलत्करकङ्गणसङ्गु संवणितम् जकृषु पशुपास्तु दुषुमुनयः वृषु कुसुमानि सुरेन्द्रगणाः तयि नृत्यति मारुतगेहपदे परिपाहि समान्त्वमतान्तगता इति श्रीमन्नारायणीये कालियनर्तनवर्णनन्नाम पञ्चपञ्चाशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षट्पञ्चाशत्तमं दशकं कालीयमर्दने भगवत् अनुग्रहवर्णनन्नाम सुचिरकम्पितकुण्डलमण्डलसुचिरमीशननर्तितपन्नगे अमरताडिदुन्दुविसुन्दरौ यदि गायति दैवतयोवते नमति यद्यतमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमदन् पद पङ्गरुहाचिरं व्यहरताकरतालमनोहरं स्वतपभग्नविभुक्तं फणागणे कलितक्षोणितशोणितपातसि फणिपतावशीतति सन्नताः ततप ततपलास्तव माधवपादयोः अयि पुरैव चिराय परिश्रुत स्वतनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्य पतैस्तवैः नुनु नुनूरीश भवन्तमयन्त्रितं फणिवधूगणभक्तिविलोकन प्रविकशत्करुणाकुलचेतसा फणिपतिर्भवताच्युतजीवितैः त्वयि समर्पितमूर्तिरवानमते रमणगौव्रजवारिधिवत्यकं फणिरिपुरन्पूर्णकरोति विरोधिताम् यदि भवद्वजनान्यतिमानयन् फणिपतिर्निरगातुरगैः समं फणिवधूजनदत्तमणिप्रज्वलति ज्वलितहारदुकूलविभूषितः तटकतैः प्रमदाश्रुविमिश्रितैः समगता स्वजनैः दिवसावतौ निशिबुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपदि तत्र भवच्चरणाश्रये
तव कृशानुररुन्धसमन्ततः प्रबुदितानत पालय पालयेत् युतयतातरवान् पशुपालकान् अवितुमाशुभपातमहानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ अतिनुतः मुदितैर्विभो हरहरे दुरितैः सह मे गतान् इति श्रीमन्नारायणीये कालियमर्दने भगवत् अनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ सप्तपञ्चाशत्तमं दशकं प्रलम्बासुरवधवर्णनम् रामसख क्वापि दिने कामदः भगवन् कथो भवान् विनिनम् सूनुभिरपि गोपानां तेनुभिरपि सौहृदो लसद्वेषग सन्दर्शयन् बलाय स्वैरो वृन्दावनश्रियौ विमलां काण्डीरैः सख बालैः पाण्डिरक मागमो वडङ्किरीडन् तावत् तावकनितनस्पृहयालुर्गोप मूर्तिरदयालुः दैत्यप्रलम्बनामा तावकनिधन भृख्यालुर्गोपमूर्तिरदयालुः दैत्यः प्रलम्बनामां प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यभिजानन्निव तेन समन्निबद्धसौहार्दक वटनिकटे पडुपशुपौ व्यापत्तन् त्वन्तव युद्धमारब्धाः गोपान् विभक्ष्य तन्वन् शङ्खं बलभद्रकं भवत्कमपि त्वद्बलवीरं दैत्यं त्वद्बलगतमन्वमन्यता भगवन् कल्पितविजेतृवहने समरे परयूतकं स्वतयिततरं शीधामानमदत्ताः पराजितो भक्तदा सतां प्रतयन् एवं बहुषु विभूमन् बालेषु बकस्सु भाग्यमानेषु रामविजितप्रलम्बाः जकारतन्तूरतो भवद्भीत्या त्वद्दूरं कमयन्तन्तं दृष्ट्वा कलिनिविहीदगरि न परे दैत्यस्वरूपमाघात् यत्रूपा सखिफलोऽपि सखितो भू उच्चतया दैत्यनोः तन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदिभिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बन्निधनमेव मारचयन् कालो विहाय सत्यः लोलं वृचे हरे हरे क्लेशान् इति श्रीमन्नारायणीये प्रलम्बासुरवधवर्णनं नाम सप्तपञ्चाशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टपञ्चाशत्तमं दशकं गोपोपाणां दावाग्निमोक्षवर्णनम् त्वयि विचरणलोले कालजालै प्रलम्बः प्रमथनविशलं सविलम्बे धेनवस्वैरचाराः
दृढकुतुकनिविष्टा दूरदूरं चरन्त्यक किमपि विपिनमैषी काक्यमीशां बभूवुः अननिगत निदाग क्रौर वृन्दावनान्ता बहिरिदमुपयाता काननन्तेन वस्ताता तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रशरविशरदम्ब व्याकुलस्तम्भमापु तदनु शकशकाय दूरमन्वीक्ष्य सौरे कलितचरणिमुञ्ज रण्यसञ्जातकेदं पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारा त्वयि गतवतिः सर्वतोऽग्निर्जृम्भे सकलहरिदिदीप्ते घोरबाङ्कारभीमे शिखिनिविकतमार्गा अत्तदत्त्वा युवाताः अहगभुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहत्तारमेकम् अलमलवदिभीत्या सर्वतो मीलयत्वं दृशमिति तव वाचा मीलिता चेक्षुतेषु कणुतव तव नोऽसौ पुत्रमुञ्जाडवीशा सपदि वौहृतिरेते कन्दपाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदि नुतिभिरुदितहासो भक्तनानाविलासक पुनरपि विपिनान्ते प्राचरपाडलाति प्रशवनिकरमात्र कर्मानुभावे तविमुख त्वयि विमुखमिवोच्चै तावपारोपहन्तं तव भजनवदन्त पङ्गमुच्चोषयन्तं तव भुजवदुतञ्ज पूरितेजप्रवाहं तपसमयमनैषि यामुनेषु स्थलेषु तदनु जलदजाले तत्त्वपुस्तुल्यभाभिः विकसदमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां कर्षता वर्षवेलां शिथितरकुहरेषु स्वैरवासीव्यनैषीः कुहरतलनिविष्टं त्वाङ्करिष्टं गिरीन्द्रक शिरिकुलनवकेका काकुभिस्तोत्रकारी स्फुटकुटजगदम्ब सोमपुष्पाञ्जलिं च प्रविदधनुभेजे देवगोवर्तनोऽसौ दशरथमुपेतान्ता भवद्भक्तचेतक विमलसलिलपूरा मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयङ्काका कवनपुरपदे त्वं देहि मे देहसौख्यम् इति श्रीमन्नारायणीये भोगो बाणादावाग्निमोक्षवर्णनन्नाम अष्टपञ्चाशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते एकोनवषष्टितमं दशकं वेणुगानवर्णनं नाम तत्त्वपूर्णवकलाय कोमलं प्रेम तत्त्वपूर्णवकलाय कोमलं प्रेमतोहनमशेषमोहनं प्रज्ञतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुहुरन्वहं श्रियग मन्मथोन्मदितमानसा क्रमात्तव तिलोकनरदास्ततस्ततः मन्मथोन्मदितमानसा मानसाक्रमा त्वत्विलोकनरतास्ततस्ततक गोपिकास्तवनशेहिरे हरे काननोपगति मव्यहर्मुखे निर्गते भवति दत्तदृष्टेः त्वत्कथेन मनसा मृके क्षणाः वेणुनाथमुपकन्य दूरतः त्वद्विलासकथयाभिरेमिरे
काननादमितवान् भवानपि सिक्तपादपतले मनोरमे व्यक्त्यया कलितपादमास्तिदः प्रत्यपूरयद वेणुनालिकां मारबाणदुदके चरीकुलं निर्विकारपशुपक्षिमण्डलं श्रावणं चतुर्शतामभिप्रभो तावकौ व्यजनि वेणुभूषितं वेणुरन्ध्रतरलाङ्कुलीतलं तालसञ्चलितपादपल्लवम् तस्थितं तव परोक्षमप्यहो सविचिन्त्य मुमुहुर्व्रजाङ्कनाः निर्विषङ्गभवदङ्गदर्शिनीः केचरीगकमृगान् पशूनपि त्वत्पदः प्रणयिकाननञ्चताः धन्यधन्यमिति नन्वमानयन् आपिबेयमतरामृदङ्गता वेणुभुक्तरशेव शेषमेकदा दूरतो पदकृतं दुराशये व्याकुलामुपरिमाशमामुकन् प्रत्यकञ्च पुनरिद्धमङ्गनाः चित्तयोनिजनितादनुग्रहा वत्सराग विवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम् रागतावज्जायते हि स्वभावान् मोक्षोपायो यत्नत शान्तवास् रागस्तावज्जायते हि स्वभावान् मोक्षोपायो यत्नतः शान्तवास्या तासान्देहं त्वत्त्वयल्लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुदेश अथ इति श्रीमन्नारायणीये वेणुगानवर्णनं नाम एकोनषष्टितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षष्टितमं दशकं गोपीवस्त्रापहरणवर्णनम् अतनातुरचेतसोन्वकं भवदङ्घ्रित्वयतास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्षो गिरिजां समाचिचन् तव नाम कथा समं सुदृशस्वा तरुबाकता नदीम् उपकारशतैरभूचयन् दयितो नन्दसुतो भवो भवेदिति नितिमासमुपाहितप्रदागा तरला क्षीरविवीक्ष्यता भवान् करुणामृदुलो नदीतटम् समयासि तदनुग्रहेच्छया नियमापसितो निजाम्बरं तटसि मन्यवमुच्यतास्तथा यमुना जलखेलनाकुलाः पुरदस्त्वामवलोक्य लज्जिताः कृपया नमिता ननास्वतः वनिता स्वम्बरजालमन्दिके निहितं परिगृह्य पूरुहक विडपन्त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनौ वशुदृशो यतायतम् इति नर्ममृदुस्मिते त्वयि ब्रुवदिव्या मुमुखे वधू जनैः अयि जीव चिरं किशोरनख तव दाशीरवशीकरोषि किम् प्रदिशां परमम्बुजे क्षणेत्युदितस्त्वं स्मितमेव दत्तवान् अदुरुह्यतडङ्कृताञ्जलिः परिशुद्धा स्वगति निरीक्ष्यताः रसनाक्यखिलान्यनुग्रहं पुनरेवं किरमप्यतामुदा विदितन्ननुवो मनीक्षितं वदितारस्तिकयोग्यमुत्तरम् यमुना पुलिने च चन्द्रिकाः
क्षणता इत्यबला स्वमूचिवान् उपकन्यभवन्मुखच्युतं मधुनिष्यन्ति वचो मृगीतृषक प्रणयातै वीक्ष्यते तदनाब्जं शनकैर्गृहं गताः निधिनन्वनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिम् इति श्रीमन्नारायणीये गोपीवस्त्रापहरणवर्णनं नाम षष्टितमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते। नारायण अखिलगुरु भगवन्नमस्ते। अथ एकषष्टितमं दशकं यज्वदत्युद्धरणवर्णनम्। ततश्च वृन्दावनतोदिदूरतः वनं गतस्त्वं कलुगोपगोकुलैः तदन्तरे भक्तधरद्विजाङ्गनाः कदम्बगानुगणगा घृणाग्रहौ वहन् ततो निरीक्ष्य शरणे वनान्तरे किशोरलोक श्रुतितन्त्रिशाकुलम् अदूरदो यज्ञपरान् द्विजान् प्रतिव्यसर्जयो सज्जयोदीति वियाचनायतान् गतेष्वतो ते पपिताय ते पितां कुमारकेशो धनयाचिषु प्रभो श्रुतिस्थिरा अप्यभिनिन् युरश्रुतिं न किञ्चिदूचुष्य महेशुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समाययुर्युक्तमिदं हि यज्वशु चिरादभक्ता खलु ते महीषुराः कथं हि भक्तं त्वयितैः समप्यते निवेद्य यत्त्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुलाय मागा इति स्मिदात्रं भवतेरितागताः तेदारगातारजनय्ययाचिरे गृहीतनाम्नि त्वयि सम्प्रमाकुलाः चतुर्विधं भोज्य सम्प्रगृह्यताः चिरन्तृदत्तत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तोर्णमाययुः विलोलपिञ्जन् चिकुरे कपोलयोः समुल्लसत्कुण्डलमात्रमीक्षिते निधाय बाहुं सुकृतं ससीमनि सितं भवन्तं समलोकयन्तताः तथा च काचित् त्वदुभागमोद्यता गृहीतहस्ता दयितेन यच्छना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ आदाय भोज्यान् अनुगृह्यताः ताः पुनस्त्वतङ्गशङ्ग आदाय भोज्या यनुगृह्यताः पुनः त्वतङ्गशङ्गहृदयोजति विलोक्य यज्ञाय विसर्जयन्निमाः सकर्तभर्तृ पिता स्वकङ्कणान् निरूप्य दोषं निजमङ्गनाचने विलोक्य भक्तिं च पुनर्विचारिभिः सुबुद्धतत्त्वै त्वमिष्ठितो द्विजैर्मरुत्पुराधीशनिरिन्दिमे गतान् इति श्रीमन्नारायणीये यच्छ्वपत्युद्धरणवर्णनं नाम एकषष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। यच्छ्वपत्नि उद्धरणवर्णनं नाम एकषष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते।
नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रिषष्टितमं दशकम्। इन्द्रयागविका इन्द्रयागविघातवर्णनम्। कदाचित् गोपाल कदाचित् गोपालान् विहितमघशम्पारविभवा निरीक्ष्यत्वं शौरे तव मदमुत्वं शितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छ को वायन् जनक भवता मुद्यम इति बभाषे नन्दस्त्वां सुतननुविधेयो मघवतः मघो वर्षे वर्षे सुखयति स वर्षेण पृथिवी नृणावर्षाय तन् निखिलमुपजीव्यं महितले विशेष तस्माकं तृणसलिलजीवादिवशवः नृणावृषाय तन् निखिलमुपजीव्यं महितले विशेष तस्माहं तृणसलिलजीवादिवशवः इति श्रुत्वा वाचं पितुरयि भवानागसरसं दिहे तन्नो सत्यं मघवजनिता विष्टिरिति यत् अतृष्टं जीवानां सृजति खलु रिष्टिं समुचिता महारण्ये वृक्षा किमिव बलिमिन्द्राय ददते इदन्तावत् सत्यै यदिकपशवो न कुलधनं तथा जीव्यायाशौ बलिरचलभद्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवाक्षितितले ततस्तेऽप्याराध्या इति जगति तत्त्वं निजजनान् भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रा नच्छन्तो बलिमददुरुच्चक्षितिप्रदे यदुप्रादक्षिण्यं शुभ्रुशमनमन्नादरयुताः त्वमादशैलात्मा बलिमखिल मा भीरपुरतः अवोचश्चैवन्तान् किमिह विदतं मे निगदितं वीरेन्द्रो नन्वेष स्वपलिमुपभुङ्क्तेष्वपुषा अयं गोत्र विशिच कुपिते रक्षितुमलं समस्ता नित्युक्ता चक्रुषु चक्रुषुरखिला गोकुलसूचक चुषक परिप्रीता याता खलु भवतु पेदा व्रजजुषक व्रजैयावत्तावन् निजमकविभङ्गन् निशमयन् भवन्दं जानन्नप्यधिकरजसा क्रान्तहृदयः असेहे देवेन्द्र ततु परचितात्मोन्नतिरपि मनुष्यत्वय्यातो मधुपिदविदेवेष्वविनयं विदत्ते चेन्नष्ट त्रिदशशतशान् कोऽपि महिमा ततश्च त्वं शिष्ये बहुपहतस् कस्य प्रियमिति प्रवृत्तस्त्वां चेतुं सकिलमघवा दुर्मदनिधिः स्वतावासं हन्तुं प्रलयजलता नम्बरभुवि प्रहिन्वन् विप्राण कुलिशमयमभ्रे भगमनः प्रदस्तेन्यैरन्त दहनमरुदात्यैर्विकसितः भवन्माया नैव त्रिभुवनपते मोहयधिकं सुरेन्द्रगृत्तश्चे त्रिजकरुणया शैलकृपया कृपया अनातङ्गोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किन्नायातो गिरिविदधि सञ्चिन्त्य निवसन् मरुत्केहादीश प्रणुतमुरवैरिन् मम गता इति श्रीमन्नारायणीये इन्द्रया इन्द्रया इन्द्रयाग्निका
इन्द्रयाग्विघातवर्णनं नाम द्विषष्टितमं इन्द्रयागविघातवर्णनं नाम द्विषष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रिषष्टितमं दशकं गोवर्धनोद्धरणवर्णनम्। तदृशिरे किल दक्षिणमक्षत तदृक्षिरे किल दक्षिणमक्षत सनिदशुम्भितकम्पितदिक्तडाः सुषमया भवदङ्गतुलाङ्कताः रजपतो परिवारितरास्त्वया विपुलकरगमिश्रैः तदृशिरे किल दक्षिणमक्षत सनिदशुम्भितकम्पितदिक्तडाः सुषमया भवदङ्गदुलाङ्कताः रजपतो परिवारितरास्त्वया कुलकरगमिश्रै तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजितशृण्वन् मा विवीतेत्यपाणिः कुलयित खलु गोत्रो दैवदङ्गोत्रशत्रोः विगतिमिगशरुन्त्या को नु संशयोऽस्मिन् यदि सकसितवादी देवगो भर्तनाद्रिं त्वरितमुदममूलो मूलतो पालतोऽप्यां तदनु गिरिवरस्य प्रोतृतस्यास्य तावत् शिखतिलमृतदेशे दूरतो पारितापे परिकरपरिमिश्रान् धेनुकोपानतस्तात् उपनिददत्ता हस्तपद्मेन शैलं भवति विद्रुतशैले बालिकाभिर्यस्पयस्यैः अभिविहितविलासौ केलिलापादिलोले सवितमिलिततेनु रेगहस्तेऽनुकण्डो यदि सति पशुपालस्तोषमयि छन्द सर्वे अधिमहान् गिरिदेशतु वामके सरसरोरुहितन्तरते चिरम् किमिदमद्भुतमत्रिबलन्विति त्वदवलोकिविरागदि गोपकैः अघगदाश्यममुष्य वडोर्गिरिं व्यदितबाहुरसावरोभये इति हरिस्त्वयि भक्तविगर्हणः दिवससप्तकमुक्रमवर्षयत् अचलति त्वयि देवपदात्पदं कलिद सर्वजले च घनोत्करे अपहृते मरुतां पदिः त्वदभिशङ्कितदीशमुपात्रव क्षममुपेयुषि वर्षवरे तथा पशुपतेऽनुकूले च विनिर्गते भुवि विभो समुपाहितभूधरः प्रमुदितै पशुभै परिरेविषे धरणिमेव भुरातृतवानसि शिरिदधरो तरणे तव कश्रमः इति नुदस्तृदसैः कमलापते गुरुपुरालय पालय माङ्गतात् इति श्रीमन्नारायणीये गोवर्धनोद्धरणवर्णनं त्रिषष्टितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुष्षष्टितमं दशकं गोविन्दपट्टाभिषेकवर्णनम्। आलोक्य शैलोत्तरणादिरूपं प्रभावमुच्चै तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय गर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव प्रभावः पूर्वादिकस्त्वयि अनुरागयेक्षाम् ऐदिष्टदावत् बहुमानभारः ततो मानोदित तत्त्वबोधः सुराधिराज सकदिव्यकव्या
उपेत्य तुष्टावस नष्टकर्वक सृष्टापदाम्बजं मणिमौलिनात्ते स्नेहस्नुतैस्त्वां सुरभिपयोभिः गोविन्दनामाकिदमभ्यषिञ्चत् ऐरावतोपाहृतदिव्यगङ्गा पादाभिरिन्द्रोऽपि च जातहर्षक जगत्त्रयेश त्वयि गोकुलेशे तदाभिषिक्ते सदिकोपवाटक नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचित्यन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमाने तु महापुरीं त्वं तावारुणि कारणमत्यरूपक ससम्भ्रमं तेन जलाधिपेन प्रभूजितस्तं प्रतिगृह्य तातम् उपागतस्तक्षणमात्मकेकं पितावत्तच्चरितन्निजेप्यक हरिं विनिश्चित्य भवन्तमेदान् भवत्पदालोकनभक्ततृष्णा निरीक्ष्य विष्णो परमं पदं तत् सुराभमन्ये स्वमिति दृशस्नातान् स्फुरत्परानन्तर सप्रवाह प्रपूर्णकैवल्य महापयोधो चिरन्निमग्ना खलु कोपसङ्काका त्वयैव भूमन् पुनरुद्धरुतास्ते करपतरवदेवन् देवरुद्रावतारे निजपदमनवाप्यन् दर्शितं भक्तिभाजां दधिकपशुपरूपी त्वं हि साक्षात् परात्मा पवन पवनपुनिवासिन् पाहि मामयेभ्यः इति श्रीमन्नारायणीये गोविन्दपट्टाभिषेकवर्णनं नाम चतुष्षष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चषष्टितमं दशकं गोपीसमागमनवर्णनम्। गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमतसादयितुं प्रवृत्तः चान्द्रेण चान्द्रमकषा शिशिरीकृताशे प्रापूरयो मुरलिका यमुनावनान्ते सम्मोचनाभिरुदितस्वरमण्डलाभिः सम्मोचयन्तमखिलं भुवनान्तरालं त्वत्वेणुनादमुपकन्य विभोतरुण्यक तत्तादृशङ्कमविचित्तविमोहमापुः सागे कृत्य निरता तनयप्रसक्ताः कान्तोपसेवनपराश सरोरुहाक्ष्यक सर्वो विसृज्य मुरलीरवमोहितासे कान्तारदेशमयि कान्तन् नो समेताः काश्चिन्निजाङ्गपरिभूषणमाददानाः वेणुप्रणादमुपकन्यकृतार्थभूषाः त्वामागता तथैव विभूषिताभ्यगा तायेव सम्रुचिरे तवलोचनाय कारन्निदम्बभुवि काचन धारयन्ति काञ्चीञ्च कण्ठभुवि देवसमागता त्वां हारित्वमात्मजगनस्य मुकुन्ददुभ्यं व्यक्तं भवाश इव मुक्तमुखी विशेषात् काचित् कुसे पुनरसज्जितकञ्जुलीका व्यामोहदप्रभृतिभिरक्ष्यमाणा त्वामाययो निर्वमप्रणयादिभार राजा विशायक मिदये कलशीधरे वे काश्चित् कृकात् किल निरेतुमपारयन्त्यक त्वामेव देव हृदये सुदृढौ विभाव्य देहौ विधूय परचित् सुखरूपमेकं त्वामाविशन् परमिमा ननु धन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यक नार्यो गदा परमहंसगतिं क्षणेन तन्त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वगन्नमृत श्रममश्नुवीय
अप्यागदाभिरभितो सुन्दरीभिः मुक्तस्मिदाद्रवदन करुणावलोके निःशीमकान्तिचलति स्वमवेक्ष्यमाणक विश्वैककृत्यकर मे भवनेश रोगान् इति श्रीमन्नारायणीये गोपीशमागमनवर्णनं नाम पञ्चषष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षष्ठितमं दशकं गोपीजनाह्लादनवर्णनम्। उपयातानां शुदृशां कुसुमायुधबाणपादविवशानाम् अभिवाञ्छितौ विधातुं कृतमतिरविता जकातवाममिव गगनः गगमुनिनिवम् उपयातानां शुदृशां कुसुमायुधबाणपादविवशानाम् अभिवाञ्छितौ विधातुं कृतमधिरविता जगातवाममिव गगनगदमुनिनिवहम् श्रावयितुं जगितः कुलवधू धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकण्यते प्रदीपां वाणीमेनि तृषपरन्ति नागा मामा करुणा सिन्धो परित्यजेत्यदि चिरौ विले पुस्तागा तासां हृदितैर्लभितै करुणाकुलमानसो मुरारे त्वं ताभिः समप्रवृत्तक यमुनापुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्तलस् सुन्दर यमुना तडान्तवीतेषु गोपीजनोदरीयै तरीयै आपादितसंसरो निशतत्वं चन्द्रकरस्यन्तलस् सुन्दरयमुना तडान्तवीतीषु गोपीजनोदरीयैः आपादितसंसरोऽन्यशीतस्त्वं सुमधुर सुमधुर नर्मालवनैः करशङ्क्रकणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुलीचकृषे वासोहरणदिने यद्वासोहरणम् वाचोकरणदिने यत्त्वासोकरणं प्रतिश्रुतं तासां तदविभोरसविवशः स्वान्तानाकान्तशुभ्रुवामदताः कन्दलितकर्मलेशं कुन्दमृदुस्मेरवक्त्रपादोजम् नन्दसुतत्वां त्रिजगत् सुन्दरमुपगूह्य नन्दिता बालाः विरहे शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्कारमयः तत्मयः विरहेष्वङ्कारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्कारमयः तत्र पुनः सङ्गमे विचित्रमिदम् राधा तुङ्गवयोधर साधुः परिरम्बलोलुपात्मानम् आराधये भवन्तम् पवनपुराधीश समय सकलगतान् इति श्रीमन्नारायणीये गोपीजनाह्लादनवर्णनं नाम षष्ठितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।
अत सप्तषष्टितमं दशकं भगवस्तिरोधानादिवर्णनम् स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दवरं प्रपन्नाः मकान्तमापूर्णतमम्बुजाक्ष्यक निलीयतेषौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामक इति स्म सर्वा कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभिरान्तावत जातकर्वां कर्वामहि कर्वा अधिप्रियाङ्गोपगतो मुरारे भवोनुपादाय गतो विदूरं तया सकस्वैरविहारकारी तिरोहिते त्वयि जाततापाः समं समेता कमलाय दाक्ष्यक अनेवने त्वां परिमार्गयन्त्यक विषादमाभु भगवन्नपारम् कासूदका चम्बककर्णिकार कामल्लिके मालतिबालवल्यकम् किवीक्षितो नो हृदयैकचोरक इत्यादिता स्वप्रवणा विलेपुः निरीक्षितोऽयं सखिपङ्कजाक्षक पुरो ममेत्याकुलमालवन्दे त्वां भावना चक्षुषीवीक्ष्य कासित् तापं सखीना त्रिगुणी चकार तदात्मिकास्ता यमुनातडान्ते तवानुचक्रुतिलचेष्टितानि विचित्य भूयोऽपि तथैव माना त्वया विमुक्ता ददृशुश्च राधां ततः समन्ता विपिने समन्ता तमोवतारावधिमार्गयन्त्यक पुनर्विमिश्रा यमुनातडान्ते दृशौ विलेपुश्च जगुर्गुणांसे तथा व्यदा शङ्कुलमानसाना व्रजाङ्गनाना करुणैकसिन्धो नगत्तत्रयी मोहनात्मा सम्प्रादुरासि तयि मन्दहासि सन्निग्धसन्दर्शनमात्मकान्तम् त्वापीक्ष्य तन्यसहसादतानि किं किन्न शक्रुप्रमदादिवारा सत्त्वं गदात् पालय मारुदेश अत इति श्रीमन्नारायणीये भगवतिरोधानादिवर्णनं नाम सप्तषष्ठितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टषष्टितमं दशकं गोपीनां भगवत्समागमातिवर्णनम् तव विलोकना कृष्णा गोपिका जनाः प्रमदशङ्कुला कृष्णा पङ्कजेक्षणा अमृतधारया कृष्णा संप्लुता इव स्थितिमिततां ततो कृष्णा स्वत्पुरोगताः तदनु काचन कृष्णा तत्कराम्बुजं सपदि गृह्णति कृष्णा निर्विशङ्कितम् कनपयोदरे कृष्णा सन्निधाय सा पुलकसौहृदा कृष्णा तस्तु क्षीचिरम् तव विभो परा कृष्णा कोमलम्बुजम् निजकलान्तरे कृष्णा पर्यवेष्टयत् जलसमुद्गतं कृष्णा प्राणमारुतं प्रतिनिरन्तदी प्रवृत्तनिरन्तदीव कृष्णा अधिहर्षुला भगदत्रपा कृष्णा कापि कामिनी तव मुखं मुकाम्बुजा कृष्णा भोगचर्वितं प्रतिगृह्यत कृष्णा वक्त्रपङ्कजे निददति गता कृष्णा पूर्णकामतां विकरुणो वने कृष्णा सौविकाय माम् अभगदोषिका कृष्णा त्वामितस्पृशे इति सरोषया कृष्णा तावदे गया सजललोचनं कृष्णा वीशितो भवाम् इति मुदाकुलैः
कृष्णा वल्लवी जनैः सममुवाहतयो वाहत कृष्णायामुने तडे मृदुकुचाम्बरैः कृष्णा कल्पितासने कृष्णबासुरे कृष्णा पर्यशोभताः कतिविधा कृपा कृष्णा केऽपि सर्वतः धृततयोदया कृष्णा केचिदाश्रिते कदिचिदीदृशा कृष्णा मातृशेषवी त्यभिहितो भवान् कृष्णा वल्लवी जनैः अयि कुमारिका रते नैव सङ्ख्यता कठिनता मयि राधे प्रेम कातरे मयि तु चेतसो राधे वो नुवृत्तये कृतमिदं मयेति राधे ऊषिवान् भवान् अयि निशम्यता रते जीववल्लभाः प्रियतमो जनो राधे नेतृषो मम दधिकरम्यतां राधे रम्ययामिनी शृणुवरोदमेद्राद राधे आलभो विभो इति गिरादिकं कृष्ण मोदमेदुरैः व्रजवधूजनै कृष्णा साकमारमन् कलितकौतुको कृष्ण कलितकौतुक कृष्णा रासकेलने गुरुपुरीपते कृष्णा पाहि मां गता इति श्रीमन्नारायणीये गोपीनां समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तं नारायण अखिलगुरु भगवन्नमस्ते नारायण अखिलगुरु भगवन्नमस्ते अथ एकोनशततमं दशकं रासक्रीडावर्णनम् केशपाशधृतपिञ्जिका विदति सञ्चलन् मकरकुण्डलं हारचालवनमालिका ललितमङ्गरागगणसौरभं पीतचेदतुत काञ्चिकाञ्चितमुदञ्जदं सुमणिनूपुरं रासकेलि परिपोषितं तव किरूपमीश कलयामके धावदेव कृतमण्डने कलितकञ्जुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले परिमण्डले अन्तरा सकलसुन्दरी युगलमिन्दिरारमण सञ्चरन् मञ्जुलान्दधनुरासकेलिमयि कञ्जनाभसमुपाददाता वासुदेव तव पासमानमिकरासकेलि रससौरभं दूरतोऽपि खलु नारदा कथित माकलय्य कुतुकाकुला वेशभूषणविलासपेशल विलासिनी सतसमावृता नाकतो युगपदा कथा वेदिवेकतो दसुरमण्डली वेणुनादकृततानतानगल गानरागगतियोजनालोभनीयमृत् पादपादकृततालमेलनमनोहरं पाणिशङ्क्वणितकङ्कणं च उङ्गुरं सलं पितकराम्बुजं शोणिबिम्बजलतम्बरं भजतरासकेलि रसगम्बरं श्रद्धया विरचितानुका श्रद्धया विरचितानुकानकृततारतार मधुरेश्वरे नर्तनेदललिताङ्गकार मणिभूषणे सम्मतेन कृतपुष्पवर्षमल मुन्मिषद्विषदाङ्कुलं चिन्मये त्वयि निलीयमानमिव शम्मुमो सवदूकुलं छिन्नसन्नुतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्दमुं समवलम्बदेष्ण तव तान्तिपारमुकुलेशना काचिताचलितकुन्तला नवपटीर सारगणसौरभं वञ्जनेन तव सञ्जुचुम्बभुजमञ्चितोरुबुलकाङ्कुरा कापि कण्डभुवि सन्निधाय निजकण्ठम तुलितकुण्डलम्
पुण्यपूरनिधिरन्वभापदवभोगचर्वितरसामृतम् इन्दिराकृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य ददुरङ्कना किमुनु दोन्मददसान्तरम् तानमीशविरदं क्रमेण किल वाद्यमेळनमुपारतम् ब्रह्मसम्मदरसाकुला सतिसि केवलं न तुरङ्गन नावितन्नपि च नीविकां किमपि कुन्दलिमपि च कञ्जुलिं ज्योतिषामपि कदम्बगन्धि विविलम्बित किमपरं ब्रुवे मोदसीं निभुवनं विलाप्य विकृतिं समाप्य तत् सततो विभो कीदृशं विदितनिर्मलाङ्गनवकर्मलेश सुभगात्मनां मन्मदासकनचेतसां पशुपयोषितां सुकृतचोदितक दावदागलितमूर्तिराधतित मारवीरपरमोत्सवान् केलिपेत परिलोलिता विरतिरा दलिता रतिलालिताभिरबलालिभिः स्वैरमीशननुसूरचापयशि चारुनामवकतिव्यताः काननेऽपि च विचारि शीतल किशोरमारुतमनोहरे सोनसौरभमये विलेशित विलासिनी शतविमोहनम् कामिनी हृदीयामिनीषु खलु कामनीयकनिदेवो पूर्णसम्मदरसार्णवं कमपि योगिगम्यमनुभावयन् ब्रह्मशङ्करमुकाणबीकपशुपाङ्गनाशु बहुमानयन् भक्तलोककमनीयरूपकमनीय कृष्ण परिपाहि मां भक्तलोककमनीयरूपकमनीय कृष्ण परिपाहि मां भक्तलोककमनीयरूपकमनीय कृष्ण परिपाहि माम् इति श्रीमन्नारायणीये रासक्रीडावर्णनम् एकोनसप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्ततितमं दशकं सुदर्शनशापमोक्षवर्णनं शङ्खचूडवधवर्णनं च वृषभासुरवधवर्णनं च इदित्तैरसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिका रमितुरम्बिका कानने समेत्व भवता समन्निशि निषेव्य दिव्योत्सवं शुकं शुशुभुरक्रत्सीत् व्रजपमुक्रनागस्तथा समुन्मुखमतो मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पश्पच्छतं बभौ स च निजान्तनुं समुपसाद्य वैद्याधरीं सुदर्शनधर प्रभो ननु सुदर्शनाग्नो नाख्योऽह्यहं मुनीन् क्वचिदपाकः सन्धे सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्यहं मुनिं क्वचिदपाकसन्तैहमा व्यतुर्वाहसं भवत्पदसमर्पणातमलताङ्कतोऽस्मीत्यसौ सुवन्निजपदै यवौ व्रजपदञ्च कोपामुदा कदा विकलुशीरिणा विकरति त्वयि स्त्रीजनैः जकारधनदानु कष्टनदानु कश्य किल शङ्खचूडो बलागा अधिधृतमनुधृत समदमुक्तनारीजनं रुरोचितशिरोमणिं अलभृते च तस्या ददाः दिनेषु जसु जनैः शकवनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाममृतपारणादायिनं विचिन्त्य किमुनालपन् विरहतापिता गोपिकाः भोजराजपृथगस्त्वकचित् कष्टतुष्टपददृष्टिररिष्टः निष्ठुराकृतिरपष्टुनिनादः तिष्ठते स्म भवते वृषरूपी चाक्वरोद जगति त्रुतिहारी मूर्तिमेष प्रगतिं प्रददानः पङ्क्तिमाशु परिपूर्ण्य पशूना
छन्दशान्निधिमवाप भवन्तम् दुङ्गशृङ्गमुखमाश्वबियन्तम् शङ्क्रुरक्षह्यरवसादवियन्तम् पत्ररूपमविदैत्यमपत्रम् मद्दयन्नमदयः शूरलोकम् चित्रमध्य भगवन् विषगाता सुस्थिराजविषसस्थितिरुर्व्यां वर्तते च विषचेतसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकानि परितावत दूरं वीक्ष्यतामयमिहोक्ष विभेदे इत्थमातहसि तैः सह गोपकैकेक कस्त्वमभवाद पुरेश इति श्रीमन्नारायणीये सुदक्षिणशापमोक्षवर्णनं शङ्खशूडवधवर्णनं वृषभासुरवधवर्णनं चेति सप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकसप्ततितमं दशकं केशीवधवर्णनम् व्योमासुरवधवर्णनं च यत्नेषु सर्वेष्वपि नावकेशी केचिशभोजेषितुरिष्टबन्धुः तान् सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रोक्षैः नादैः समुद्वेचित सर्वलोकः भवद्विलोका पदिको भवानीं ममत्यपाप नरावतत्वां दास्यार्पिताङ्क्रे तव दाक्षयेशक चिक्षेप वक्षो लुविनामपातं भृगोपदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहा प्रवञ्चयन्नस्य पुराञ्चलन्त्रा अमुञ्च शिक्षे विददूरदूरं सम्मोचितो वीक्ष्यति मोचितेन क्रोधोष्मणाघातितुमातृतस्त्वां सौवाहदण्डे कृततीश्च वाघा दण्डन्यदास्तस्य मुखे तथानीं तद्वृत्तिरुद्धश्वसनो गतासुः सप्ते भवन्नप्ययमैक्यमागा आलम्बमात्रेण पशोऽसुराणां प्रसादके नूत्न इवाश्वमेधे कृते त्वया हर्षवश सुरेन्द्राः सन्तुष्टो केशवनामधेयम् कंसायते शौरिसुतत्वमुक्त्वा तन्तत्त्वदोत्कं प्रतिरुत्यवाच चातेन के शिक्षपनावसाने श्रीनारदेन त्वमिषुष्टुतो भूः कथाविद्गोपै शतकाननान्ते निलायन क्रीडन लोलुपं त्वां मयात्मजप्राव तुरन्दमायक व्योमाविदो व्योमचरोपरोधि सचोरपालायित पल्लवेषु चोरायितो गोपपशिषु पशूंश्च गुहासु कृत्वा विदते शिलाभिः त्वया च भूत्वा परिमर्दितो भू देवौ विदैश्च बुधकेलिवेदैः आनन्दमोचा मधुलाव्रजस्य पदे पदे नूतनयन्नसीमां परात्मरोविन् भवनेशभायाः इति श्रीमन्नारायणीये ये केशीवधवर्णनं व्योमासुरवधवर्णनं नाम एकसप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रिसप्ततितमं दशकम् अक्रूरक्षगोकुलयात्रावर्णनम् संशोधनारदगिरा रजवा संशोधनारदगिरा
व्रजवासिनं त्वाम् आकण्यदीनहृदयः स हि कान्तिनेयम् आहूय कार्मुकमगच्छलतो चलतो भवन्तम् आनेतु मे नमहिनो दहिनाथशायिन् अक्रूर एष भवदङ्कृपरश्चिराय त्वत्तः शनाक्षममनाक्ष क्षितिपालभीत्या तस्यान्ययैव पुनरीक्षितुमुद्यत मुद्यतस्त्वाम् आनन्दभारमधिपूरितरं बभार सोऽयं रथेन सुकृति भवतो निवासं गच्छन्मनोरथगणा त्वयि तार्यमाणा आस्वादयन् मुहुरपायवयेन तयेन तै आस्वादयन् मुहुरपायवयेन दैवं सम्प्रार्थयन् पदिन किञ्चिदव्यजात्ना द्रक्ष्यामि वेदशतगीत कतिं पुमांसं सम्प्रक्ष्यामि किमस्विदभिनाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः चादित्यं निनाय स भवन्मयमेव मार्गं भूय क्रमादभिविशन् भवदङ्घ्रिभूतं वृन्दावनं करविरिञ्च सुराभिवन्त्यम् आनन्दमग्नैव लग्नैव प्रमोगे किङ्किन्दशान्तरमवा वापनभङ्गजाक्ष पश्यन्नवन्तद भवद्विकृतिस्थलानि त्वां शुश्रवेष्टद भवच्चरणाङ्गितेषु गिम्भ्रूमके बहुजना हि तथाभिजाताः एवं तु भक्तितरला विरला परात्मन् सायं स गोप्य भवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोक्यमानः गच्छन् भवद्भवनसन्निधिमन्व्ययासि तावद्ददश पशुदोहविलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् भुवन् भवन्तमयमग्रजनवन्तमन्द ब्रह्मानुभूतिरससन्तुमिवोत्वमन्तम् सायन्तनाप्लवविशेषविक्तगात्रौ दशौ वीदनील रुचिराम्बर शायन्दनाप्लवविशेषविविक्तगात्रौ स्वपीदनीलरुचिरां परलोभनीयौ नादिप्रपञ्चधृतभूषण चारुवेशौ मन्दस्मिताद्रवदनौसौ युवान्तदश दूरात्रदासमवकृत्य नमन्दमेनम् उत्थाप्य भक्तकुलमौलिमतो बभूकन् कषान्मिताक्षरगिरा कुशलानुयोगी पाणिप्रकृत्य सफलोदगृहन्निनेत नन्देन शागममितादर मर्चयित्वा तय्यादवं तदुदितान् शमय्य वार्तां गोपेषु भूपतिनिदेशकथान् निवेद्य नानागताभिरिगतेन निशामनैषीः चन्द्रागृहे किमुद चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूतो विलम्बते इति प्रमादिभिरुच्चैः आराशङ्कितो निशिमरुत्पुरनादवायाः इति श्रीमन्नारायणीये त्रिसप्ततितमं दशकम् अक्रूरक्ष गोकुलयात्रावर्णनं नाम त्रिसप्ततितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायण अखिलगुरो भवन अखिलगुरो नारायणाखिलगुरो भगवन्नमस्ते अथ त्रिसप्ततितमं दशकं समाप्तम् त्रिसप्ततितमं दशकं भगवतो मथुरा प्रस्थानवर्णनम् निरमय्यतवादयानवार्ता
कृशमाता पशुपालपालिकास्ताः किमिदं कथन्विधीमाः समवेदा परिदेवितान्यकुर्वन् करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजेतन्नन्यनाथाः वदनः किमुदैवमेवमासी इति तास्त्वत्कथमानसा विलेपुः चरमप्रकरे प्रतिष्ठमानः सकवित्रा निजमित्रमण्डलैश्च परितापपरन्नितम्बिनीनां शमयिष्यन्यमुच्चः गायमेकम् अचिरादुपयामि सन्निधिव्वक बबिता साधुमयैव सङ्गमश्रीः अमृताम्बुनितौ निमज्जयिष्ये धृतमित्याश्वसितावदूरकाशीः स विषादपरञ्च याञ्चक परञ्च याञ्चमुच्चैः अतिदूरौ वनिताभिरीक्ष्यमानः मृदुदत्तिषि पातयन्नवाङ्गान् सबलो क्रूरतेन निर्गतो भूः अनसा बहुलेन पल्लवाना मनसा चानुगतोदवल्लवाना वनमातमृगौ विषन्न वृक्षम् समतीतो यमुनादडीमयासीः नियमाय निमज्ज वारिणि त्वा अभिवीक्ष्यात तरतेऽपि कान्तिनेयः विवशो जनिकिन्वितो विभोस्ते ननु चित्रं त्ववलोकनं समन्ता पुनरेष निमज्ज पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे हरिकम्बुगदाम्बुजैः सुरसिद्धौ कबरीतमालुलोके सतता परमात्मसौख्यचिन्तौ विनिमग्न प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतौ ययौ त्वाम् किमु शीतलिमामहाजले यत् पुलकोऽसादिति चोदितेन तेन अधिहर्षनिरुत्तरेण सार्धम् रतवासी पवनो पाहि मां त्वम् इति श्रीमन्नारायणीये भगवतो मथुरा प्रस्थानवर्णनं नाम त्रिसप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते